ॐ अथ तृतीयो घटस्त्वः ॐ नमस्त्रिपुरसुन्दर्यै देवी त्र्यम्बकपत्नी पार्वती सती त्रैलोक्यमाता शिवे शर्वाणि त्रिपुरे मृडानि वरदे रुद्राणि कात्यायिनि भीमे भैरवी चण्डी शर्वरी कले कलाक्षये शूलिनि त्वत्पादप्रणतानन्यमनसः परान् कुलान् पाहि नः उन्मत्ता इव सग्रहा इव विषव्यासक्तमूर्छा इव प्राप्तप्रौढमदा इवातिविरहग्रस्ता इवार्त इव ये ध्यायन्ति हि शैलराजतनया ध्यानस्थ एकाग्रता त्यक्तोपाधिविविधरागमनसो ध्यायन्ति वां ब्रुवः देवी त्वां सकृद्देव यः प्रणमति शून्यवृतस्तं नमन्त्या जन्मसुपदङ्घ्रित्पीठबिल्लुठरकोटिकोटिछटः या त्वामर्चयति सोऽर्चते सुरगणैर्यः स्तौति स स्तूयते यस्त्वां ध्यायति तं स्मरार्तिविधुरा ध्यायन्ति वां भ्रुवः ध्यायन्ति ये क्षणमपि त्रिपुरे हृदि त्वां लावण्ययौवनधनैरपि विप्रयुक्ताः ते विस्फुरन्ति ललितायतलोचनानां चित्तैकभितिलिखितप्रेप्तिमः पुमांसः एतं किं नु दृशापि वाम्युत विशामस्य मङ्गं मङ्गैर्निर्जैः किं वामुं निगलाम्यनेन सहसा किं वै कथमाश्रये तस्येत्थं विवशो विकल्पघटनाकूतेन योषिज्जनः किं तद्यन्न करोति देवी हृदये यस्य तामावर्तसे विश्वव्यापिनी यद्वद् ईश्वर इति स्थानान्वनन्याश्रयः शब्दः शक्तिरिति त्रिलोकजननी तय्येव तथ्यस्थितिः इत्थं सत्यपि शक्नुवन्ति यदि मः शूद्राः रुजो भाजितुं त्वद्भक्तानापि न शृणोषि च रुषा तद्देवी चित्रं महत् इन्दोर्मध्यगतां मृगाङ्कसदृशछायां मनोहारिणीं पाण्डुत्फुल्लसरोरुहासनगतां स्निग्धप्रदीपछविं वर्षन्तीम् अमृतं भवानि भवतीं ध्यायन्ति ये देहिना ते निर्मुक्तरुजो भवन्ति विपदः प्रोझन्ति तां दूरतः पूर्णेन्दुः शकलैरिवातिबहलैः पीयूषपूरैरिव क्षीराब्धिलहरीभरैव सुधापङ्कस्य पिण्डैरिव प्रालेयैरिव निर्मितं तव वपुध्यायन्ति ये श्रद्धया चित्त अन्तर आर्तिनिहिततापविपदास्ते सम्पदं बिभ्रति ये संस्मरन्ति तरलां सहलोलसन्तीं त्वां ग्रन्थिपञ्चकविधं तरुणार्कशोणां रागार्णवे बहलरागिणी मज्जन्तीं कृत्स्नं जगद्यति चेतसि तान् मृगाक्षयः लाक्षारसनपितपङ्कजतन्नुतन्वीमन्तः स्मृत्यनुदिनं भवतीं भवानि यः तं स्मरप्रतिम अप्रतिमस्वरूपा नेत्रोत्पलैर्मृगदृशो वृषमर्चयन्ति सुतमा त्वां वाचामव्यक्तां हिमकुन्देन्दुरोचिषं कदम्बमालां बिभ्राणामापदतललम्बिनीं मूर्णीन्दोः सितपङ्कजासनगतां प्रालेयपाण्डित्विषं वर्षन्तीममृतं सरोरुः भुवो वक्त्रेऽपि रन्ध्रेऽपि च अच्छन्ना च मनोहरा च ललिता चातिप्रसन्नापि च त्वामेव स्मृतां स्मरार्दयिते वाक् सर्वतो वल्गति दतातीष्टान् भोगान् क्षप्यति रिपून् हन्ति विपदो दह्यादिव्याधिशम्यति सुखानि प्रतनुते हठादन्तर्दुःखं दलयति पिनिष्टिष्टविरहं सकृद्ध्यायाता देवी किमिव निरवद्यं न कुरुते यः त्वं ध्यायति वेत्ति विन्दन्ति जपत्यालोकते चिन्त्यन्तन्वेति प्रतिपद्यते कलयति स्तौत्याश्रयत्यर्चयति यः च त्र्यम्बकवल्लभे तव गुणानकर्ण्यत्यादरात् श्रीन गृहाधिपैति विजया तस्याग्रतो धावति किं किं दुःखं दनुजदलिनी क्षीयते न स्मृतायां का कीर्तिः कुलकमलिनी ख्याप्यते न स्तुतायां
काकासिद्धिसुरवरुणते प्राप्यते न अर्चितायां कं योगं त्वयि न चिन्नुते चित्तम् आलम्बितायां ये देवी दुर्धरकृतान्तर्मुखान्तरस्था ये कालिकालाग्नपाशनितान्तबद्धः ये चण्डिचण्डकुरकल्मषं सिन्धुमग्नः तान् पासि मोचयसि तारयसि स्मृतैव लक्ष्मीवशीकरणचूर्णसहोद्धारिणि त्वत्पादपङ्कजरजांसि चिरं जयन्ति यानि प्रणाममिलितानि नृणां ललाटे लुम्पन्ति दैवलिखितानि दुरक्षराणि रे मूढः किम् अयं वृथैव तपसा कायः परिक्लिश्यते यज्ञैर्वा बहुदक्षिणैः किमतरिरिक्ती क्रियन्ते गृहा भक्तचेद अविनाशिनी भगवती पादपद्मद्वयी सेव्यता मुनीन्द्राम्बुहात् पत्रसुभगा लक्ष्मीपुरो धावति याचे न कञ्चन वञ्चयामि सेवे न कञ्चन निरस्तस्मै तदैन्यः श्रीलक्ष्मं वसे मद्रुमद्मे भजे वरस्त्रीदेवी हृदि सुपुरति मे कुलकामधेनुः शब्दब्रह्ममयी स्वेच्छे देवी त्रिपुरसुन्दरी यथा शक्ति जपं पूजां गृहाण परमेश्वरी नन्दन्तु साधकः सर्वे विनश्यन्तु विदूषकः अवस्थाशाम्भवी मे अस्तु प्रसन्नोऽस्तु गुरुः सदा दर्शनात् पापशमनी जपान् मृत्युविनाशिनी पूजिता दुःखदौर्भाग्यहरा त्रिपुरसुन्दरी नमामि यामिनीनाथलेखालङ्कृतकुन्तलां भवानीं भवसन्तापनिवारणसुधानदीं मन्त्रहीनं क्रियाहीनं विधिहीनं च यद्गतं त्वया तत्क्षम्यतां देवी कृपया परमेश्वरी इति श्रीपञ्चस्तव्यां घटस्त्वा तृतीयः।